ं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहूरुपादं बहूदरं बहुदंश्राकरालं दृष्ट्वा लोकाप्रव्यथितास्तथाहम् रूपं महत्ते हा तर्वत द्वित्वाक्षमुत्ताकितावत् बहुवक्त्र नेत्रं वक्त्रि तावत् नेत्रं ने दीर्घमु दाद आघात रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो हाबाहो बाहु, दीर्घमु बहुबाहु रूपादम् महाबाहो बहुबाहूरुपादं बहूदरं हू दीर्घमु बहुदंष्ट्रा करालन् बहुदंष्ट्रा अनुस्वारं नासिकव उच्चारेण पक्किन मूर्धन्य शाकि अल्पप्राणि टावतु रावत्तु बहुदंष्ट्रा करालन् अनुस्वारम् उच्चारेण దృష్ట ప్రవ్యుష్ట్రువకన మూర్ధన్య షాఖి టావత్తు దృష్టవా లోకా రెండు దీర్ఘములు విసర్గోచ్చారణ పక్కనున్న పదములోని ప అందుకుంటూ శ్వాస వదిలి ప లాగా పలుకుతూ दृष्ट्वा लोकाप्रव्यथितास्तथाहम् प्रव्यमेदाघात थितास्तथाहम् महाप्राणक्षमुत्थि तर्वात् अल्पप्राणता दीर्घमतो दानिमीदाघाता थितास्तथा साकि तर्वत महाप्राणता महाप्राणथादीर्घमतो स्थितास्तथाहम् प्रव्यथितास्तथाहम् दृष्ट्वा लोकाप्रव्यथितास्तथाहम् श्लोकम् रूपं महत्ते नेत्रं बहु महाबाहो बहुबाहूरुपादम् बहूदरं बहुदंशा करालं दृष्ट्वा लोका प्रव्यथितास्तथाहम्